विद्यते भव न भव विद्यते ततः उभयोऽपि दृष्टोऽन्तः तनयोस्तस्य दक्षिभिः ಮತ್ತೆ न ततो विद्यते भव न भव विद्यते ततः उभयोरपि दृष्टोऽन्तः तनयोस्तस्य दक्षिभिः ಲಾಸ್ಟ್ ಟೈಮ್ ಲಾಸ್ಟ್ ಒಂದ್ಸತಿ ಹೇಳ್ಬಿಡಿ न ततो विद्यते भव न भव विद्यते ततः उभयोरपि दृष्टोऽन्तः तनयोस्तस्य दक्षिभिः ನಮಸ್ತೆ नमस्ते ಹರೇ ಕೃಷ್ಣ हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे कृष्ण